उच्छिष्ट गणेश कवचम् देव्योवाच। देवदेव जगन्नाथ सृष्टिस्थितिलयात्मका विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चाशु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच। शृणु देवे प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् उच्छिष्ट गणनाथस्य कवचं सर्वसिद्धिदम्। अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम्। एकान्ते निर्जनेऽरण्ये गौवरे च रणाङ्गणे सिन्धुतीरे च गङ्गाया कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत्। स्नानशौचादिकं नास्ति नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये। सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वरग्नाय ब्राह्मणे गमनाय च अशक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं न दातव्यं न दातव्यं कदाचन गुरुभक्ताय दातव्यं सच्छिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण यन्यथा न च सिद्ध्यते। गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्ष सिद्धिदं देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनो। आकाशे च फलं प्राप्तं नान्यथा वचनं मम। एषा राजवती विद्या विना पुण्यं न लभ्यते। अथ वक्ष्यामि देवेशे कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलप्रदं। ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्रे छन्दो ऋषिः सदा मुखे। हृदये पातु मां नित्यामुच्छिष्ट गणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयो। कामकेलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायक। शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकं हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके। उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु। भूतेश्वरः परः पातु अस्यं जिह्वं स्वयं वपु तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके। गम्बीजं च तथा रक्षेत् तथा त्वग्रे च पृष्ठके। सर्वकामश्च हृत्पातु पातु मां च करद्वये। उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं तथा कट्यां द्वावोरो सिद्धिदायक। जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तमुच्छिष्ट गणनायक। आपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशाष्टौ च तथाकाशे पाताले विदिशाष्टके। अहर्निशं च मां पातु मदचञ्चललोचनः। जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः। इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतं त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः। बाह्यमभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः। सर्वसिद्धिप्रदं देवे कवचामृद्धिसिद्धिदम्। एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम्। इदं रहस्यं कवचमुच्छिष्ट गणनायकं सर्ववर्मसु देवेशे इदं कवचनायकम्। एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते। धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां। शिवपुत्रः सदा पातु पातु मां सुरार्चिता। गजाननः सदा पातु गणराजश्च पातु मां। सदा शक्तिरतः पातु पातु मां कामविह्वलः। सर्वाभरणभूषाढ्य पातु मां सिन्दूरार्चिता। पञ्चमोदकरः पातु पातु मां पार्वतीसुता। पाशाङ्कुशधरः पातु पातु मां च धनेश्वरः। गदाधरः सदा पातु पातु मां काममोहितः। नग्ननारीरतः पातु पातु मां च गणेश्वरः। अक्षयं वरदः पातु शक्तियुक्ति सदा पातु। बालचन्द्रः सदा पातु नानारत्नविभूषिता। उच्छिष्टा गणनाथश्च मदाघूर्णितलोचना। नार्योनिरसास्वादः पातु मां गजकर्णकः। प्रसन्नावदनः पातु पातु मां भगवल्लभः। जटाधरः सदा पातु पातु मां च किरीटिका। पद्मासनस्थितः पातु रक्तवर्णश्च पातु मां। नग्नसाममदोन्मत्तः पातु मां गणदैवतः। वामाङ्गे सुन्दरे युक्तः पातु मां मन्मथ प्रभो। क्षेत्रपापिशितं पातु पातु मां श्रुतिपाठकः। भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः। स्मिताननः सदा पातु श्रीगणेशकुलान्वितः। श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः। श्वेतार्कगणनाथश्च हरिद्रागणनायकः। पारभद्रगणेशश्च पातु सप्तगणेश्वरः। प्रवालकगणाध्यक्षो गजदन्तो गणेश्वरः। हरबीज गणेशश्च भद्राक्ष गणनायकः। दिव्यौषधि समुद्भूतो गणेशश्चिन्तितप्रदः। लवणस्य गणाध्यक्षो मृत्तिका गणनायकः। तण्डुलाक्ष गणाध्यक्षो गोमयश्च गणेश्वरः। स्फटिकाक्ष गणाध्यक्षो रुद्राक्ष गणदैवता। नवरत्न गणेशश्च आदिदेवो गणेश्वरः। पञ्चाननश्चतुर्वक्त्र षडानन गणेश्वरः। मयूरवाहनः पातु पातु मां मोषकासनः। पातु मां देवदेवेश पातु मां ऋषिपूजिता। पातु मां सर्वदा देवो देवदानवपूजितः। त्रैलोक्यपूजितो देवा पातु मां च विभुः प्रभो। रङ्गस्थं च सदा पातु सागरस्थं सदावतु। भूमिस्थं च सदा पातु पातलस्थं च पातु माम्। अन्तरिक्षे सदा पातु। आकाशस्थं सदावतु चतुष्पदे सदा पातु त्रिपदस्थं च पातु मां बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनं राजद्वारस्थितं पातु पातु मां शीघ्रसिद्धिदा भवानी पूजिता पातु ब्रह्मा विष्णु शिवार्चितः। इदं तु कवचं देवे पठनात् सर्वसिद्धिदम् उच्छिष्ट गणनाथस्य समन्त्रं कवचं परं स्मरणाद् भूपतित्वं च लभते सङ्गतां ध्रुवं वाचा सिद्धिकरं शीघ्रं परसन्याविदारणं स्मरणाद् भूभुजत्वं च लभते सङ्गतां ध्रुवं वाचा सिद्धिकरं शीघ्रं परसन्याविदारणं प्रातर्मध्याह्नसायाह्ने दिवारात्रौ पठेन्नरा चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकं सुदारा सुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जले तवानलेरण्ये सिन्धुतीरे सरित्तटे श्मशाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवं सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादे यक्षराक्षसजे भये राक्षसी यक्षिणी क्रूरा शाकिनी डाकिनी गणा राजमृत्युहरं देवे कवचं कामधेनुवत् अनन्तफलदं देवे सतिमोक्षं च पार्वते कवचेन विना मन्त्रं यो जपेद्गणनायकम् इह जन्मानि पापिष्ठो जन्मान्ते मोषको भवेत्। इति परमरहस्यं देवदेवार्चनं च कवच परमदेव्यं पार्वते पुत्ररूपं पठति परमभोगैश्वर्यमोक्षप्रदं च लभते सकलसौख्यं शक्तिपुत्रप्रसादात्। इति परमरहस्यं देवदेवार्चितस्य कवचमुदितमेतत् पार्वतेशेन देव्यै पठति स लभ्यते वै भक्तितो भक्तवर्या प्रचुर सकलसौख्यं शक्तिपुत्र प्रसादात्। इति श्रीरुद्रयामलतन्त्रे उमामहेश्वर संवादे श्रीमदुच्छिष्ट गणेश कवचम्।